सरस्वती रविशोक्र बृहस्पति पञ्चेतान् संस्मरे नित्यं वेदवाणी प्रवर्तते सरस्वती महाभागे वरदे कामरूपिणे विश्वरूपविशालाक्षे देवेत्या परमेश्वरी हरि ॐ मा चन्दः ब्रह्माचन्दः प्रतिमाचन्दः अत्रिवयचन्दः भक्ते चन्द उक्षणे चन्द प्रियति चन्द नुटभचन्द विराट्चन्द गायत्री चन्द त्रिटुभचन्द जगति चन्द पृथ्वी चन्द अन्तरिक्षन्द गोचन्द जाचन्द स्वचन्द नक्षत्राणि चन्द वाक्चन्द मनश्चन्द कृष्टिश्चन्द हिरण्यञ्चन्द गोचन्द जाचन्द स्वचन्दः हरि ॐ गणानन्द्वा गणपतिको हवामहे प्रियानन्द्वा प्रियपतिको हवामहे निधिनन्द्वा निधिपतिको हवामहे वशो मम आहमया निग्रवदमा त्वमया निग्रवदम्मा गायत्री दृष्टुभजगद्यानुष्टुभञ्चा सह प्रियशुष्णिया ककशचेभ्यः साम्यान् तत्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च षट्पदाः विछन्दाजाश्च सछन्दाः शोचेभ्यः साम्यान् तत्वा शास्तोमाः सछन्दस आवर्तः प्रमारिकया सप्तदेव्याः पूर्वेखां पन्थामनुदश्य धीरा अनवाले वीरेरत्यो नरसमिन्न जजाग्रतो दूरमुदेति देवान् तदु सप्तशततिर्वेति दूरङ्गमञ्ज्योतिखान् ज्योतिरेकं तन्नमे मनः शिवसङ्कल्पमस्तु येन कर्मण्यपशो मनेखेण जग्ने क्रमणवन्तो विदते कुदीराः जदपूर्वं चक्षमन्तः प्रजानां तन्नमे मनः शिवसङ्कल्पमस्तु यत् प्रज्ञानमुदचेतो ज्योतिस्तरज्योतिरन्तरमृतं प्रजाशो जडमान्नरिते किञ्चन कर्म क्रियते तन्नमे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भविष्यत् प्रगृहीतममृतेन द्रवं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु जठमेन्द्रिचः रामयजुगोखे जठमेन् प्रतिष्ठिता रत्नाभाविवाराः जठमेन् चितकुसृपमोदम् प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु हरि ॐ सुखारतिरर्वाणि भजन्नमनुचात्रे नीयते भेदुर्वाजिन एव हतपतिरञ्जजिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरि ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपातः शवोमेको सर्वतस्मृतवादेतिष्ठजडाङ्गुलं महापुरुष एवेदको सर्वन् जलबोधं यच्च भाव्यं उदाव्रतद्वरेणानो जदन्नेनातिरोहति एतावानस्य महिमातो जायस्य पुरुषः पादोष विषवा भूतानि त्रिपादशामृतं दिविः त्रिपादोर्ध्व उदितपुरुषः पादोषेहा भवत् पुनः ततो विषवङ्प्यकरा मशासनानशने अभि ततोऽपिराड्जायदपि राजो अधिपुरुषः रजादो अत्यरिष्यत पश्चात् भूमिमतो पुरः तस्मात्तगन्या सर्वभूताः डाम्बृतां बृहदाज्यं भरोदाञ्जगरे वायव्यानारण्याग्राम्या च ये तस्मात्तगन्या सर्वभूतारिचः सामानि जगनीरे छन्दांसि जगनिरे तस्माद्यदुष्मा अजायत तस्मादर्वा अजायन्त एके चोभयादतः गावो जगनिरे तस्मात् समाजाता अजावय ताञ्जग्नां प्रहरिगि प्रोक्षन्नपुरुषं जातमग्रतः तेन देवा अयजन्त साध्य लिखजचाये जदपुरुषं व्यतदु कथिताभ्यकल्पयन् मुखं किमशानिदकिं बाहो किमोरोपाद उच्यते ब्राह्मणस्य मुखमासेद् बाहो राजन्यः कृतः
ओरोदश चतुर्वेस्य पदव्यागो शूद्रो अजायत चन्द्रमा मनसो जात जगशोः सूर्यो अजायत श्रोत्राद्वाजुश्च प्राणश्च मुखादग्निरजायत नाभ्य आसीदन्तरिक्षको शेष्णार्द्योः समव्रतत पदव्याम्बो मृदिशः श्रोता तथा लोकान् अकल्पयन्नः जतपुरुषेण हविका देवा जग्नमतन्वत वसन्तो शासीदाजङ्घ्रिक्मद्मः सरतभिः नवताशासन्नपरिदयत् सप्तशमिदा कृताः देवा जग्नजन्तन्नवाना अपतनन्न पुरुषं पतुम् जग्नेन जग्नमय जन्तदेवातानि धर्माणि प्रथमान्यासन् देहना महिमान सचन्द्र यत्र पूर्वे साध्याः सन्ति देवाः दभ्यः सामृताः प्रतपैरसाज विश्वकर्मणः समव्रतताग्रे तस्य त्वष्टा विदद्रूपमेति तन्मृतस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्ण तमसः परस्तात् तमेव विदितवाद्युमृत्युमेति नान्यः पन्था विदधेयनाय प्रजापतिचरति गर्भे अन्तर्जायमान बहुधा विजायते तथे योनिं परिपशन्ति देरास्तस्मेनस्तत्तरभवनानि विधवा जो देवेभ्य आतपति जो देवानां पुरोहित पूर्वो जो देवेभ्यो जातो नमः रोचाय ब्राह्मणे रोचं ब्राह्मणं जनयन्तो देवा अग्रे तदब्रुवन्न जस्त्वेवं ब्राह्मणो विद्यातस्य देवा आसन्वसे श्रीषते लक्ष्मीशपदन्या वहोरात्रि पार्श्वे नक्षत्राणि रूपमश्विनौ व्याप्तं महासनन्निखाणामयिखाणा सुरबलोकं मयिखाणा हरिः ॐ आसुः शिशान भृगवो न भीम गणगणः क्षोभणसचरखणीनामः शङ्करनन्दनो निमिक एकवीरः शतकोशेन अजेतशातमिन्द्रः शङ्करनन्दनेन निमिकेण जुषुणुना जित्कारेण दुश्चवनेन दुषुणुना तदिन्द्रेण जयतदं जुदो नर इकोस्तेन वृषणाशयकोस्तेन निषङ्गिभिर्वशेषक सृष्टा सायुध इन्द्र गणेन षक् दृष्टचित्तोमप बाहो षडौग्रधनव प्रतिष्ठाभिरस्ता प्रियपदे परिधियारदेन रक्षोहामितराम् अपवादमानः प्रभञ्जन्तसेनाः ब्रह्मणजुराजनसमागमेदवितारथानाम् फलविघ्नायस्तवीरः प्रवीरः षड्वानवाजी सहमान उग्रः अभिवीर अभिशतवासहो जाजेत्रमेन्द्ररथमातिष्ठगोविद गोत्रविदं गोविदं वज्रबाहो जयन्त प्रणमन्तमोजषा इमकोढजाता अनवीर्यत्वमेन्द्र कोशकायो अनुषकारपद्वम् अमिगोत्राणि सागाहमानदयो वीरः शतमान्युरिन्द्रः तुस्तवन प्रतनाखाड्यो द्योषमाककोशेन अवत प्रयतसो इन्द्र आशां नेतां बृहस्पतिर्दक्षिणा यत्नः पुर एतु सोमः देवसेनानाम् अभिवञ्जतेनां जयन्तीनां मरुतो जन्तौ ब्रह्म इन्द्रश वरुणश राज्ञ आदित्यानां मरुताग्गो षड उग्रम् महामनज भुवनच वान गोको देवानां जयतामुदस्तात् ऊर्ध्वखये मघवन्यायुधानुशतवानां मामकानामनाकोशेः ऊर्ध्वतन्वाजिनां वाजिनानुद्रथाना जयन्ता जन्तुकोकाः शमाकमेन्द्रः समर्थे कुद्वे शमाकञ्ज इकवस्ता जयन्तो शमाकम्बीर उदरे भवन्त शमाम् उदेवा हवतः वेगो अमेकाञ्जितं प्रतिलोभयन्ति गृहाण्यङ्गन्यापवे परेहि अभिप्रेहि निर्दातुषो करन्ति रामितरास्तमसा सचन्तम् अवसृष्टा परापद सर्वे ब्रह्मषकोषिते गच्छामित्रान् प्रपदस्व मामिख
कंचन चिकः प्रेता जयता नर इन्द्रो वः धर्मजत उग्रावः सन्त बाहो नाद्रिगायता षद अषौजासेना मरुतः परेखामवेदिन ओजशास्प्रध्वमानाताङ्गुहत तमसा पप्रतेन जतामि अन्यन्न जानन्नायत्र बाणाः सम्पतन्ति कुमाराभिषिका इव तन्न इन्द्र बृहस्पतिर्दितिः शर्मजचद पिडवाः शर्मजचद मरमाणि ते परमणा चादयामि सोमशतवा राजामृतेनानुवस्ताम् ओरोरबर्य वरुणस्ते करुणोतु जयन्तदवानुदेवा मदन्तो हरिः ॐ बिभ्राड प्रीत्पिपदो सौम्य मदवाजिघ्नता पतापविहुतम् पादजूतो जो अभिरक्षतित्मना प्रजाः पपगपरुधा विराजते उदतञ्जातवेदशन् देवां वहन्ति केतव दृशे पिटवाय सूरजम् चेनापावकचक्षसा पुरल्यन्तञ्जनाम् अनत्वं वरुणस्य वशसि देव्यावद्वर्जु आगतको रथेन सोऽर्दुत्वा मदवाजिघ्नकोशमञ्जाते तां प्रकनता अयमेन चित्रं देवानां तां प्रकनता पूर्वता विश्वते मता ज्येष्ठतां ब्रहि कदको स्वरविदं प्रतेजेन प्रजनन्दो हटे ध्वनिमाशो जयन्तमनुया सुप्रदशे अयं वेणश्चोदयत प्रश्नगर्भा ज्योतिर्जरायुरजशो विमाने इममपाग्गो सङ्गमे शूर्दस्य शिशुनमपितमतिमिरिहन्ति चित्रं देवानामुदगादनेकां च मित्रस्य पारुणस्याग्नेः आप्राद्याव प्रथमे अन्तरिषको सूर्ये आत्मा जगत तु कश्च आन इडा ब्रुवदते स्वस्ति विश्वानरः सविता देव एतो अपि जता दिवान मतशदान विश्वं जगति वेदवे मणिका यत्र गत्र वत्रहन्नुदगा अपि सूर्ये सर्वदतीन्द्रदेवशे तरणेर्विश्वदशद ज्योतिर्गतशे सूर्ये विश्वमाभासिरोचनम् तदसोजश देवैतवन्तानमयदं मध्याकर्तोर्पितदकोषञ्जपार यदेदयुक्तारितार्थदात्री पाष्णुते श्रीमष्मये तन्मित्रस्य पारुणस्याभिचक्षे सूर्यो रूपे करुणुते दूरुपस्थे अनन्तमन्यतु सदसपाय कृष्णमन्यदुदिता सम्भरन्ति बणमहामसि सूर्ये बडादित्य महामसि महस्ते शत महिमा मनस्ते देवता देव महामषे बड सूर्यस्य सर्वसा महामषे सत्रा देव महामषे मन्ना देवानां सूर्यः पुरोहित विभुज्योतिद्राव्यं त्रायन्तैव सूर्ये विश्वेदिन्दस्य पक्षतपशो निजाते जनमान ओजषा प्रतिभागन्धदेम अद्यादेवा उदिता सूर्यस्य निरघोषः पिप्रदा निरवद्याद तन्नामितर वरुण मामहन्तामदितिः सिन्धुः व्रतवे उतद्योः आग्नेन रजसा व्रतमान निवेशयन् व्रतं व्रतं च हिरण्मयेन सविता-रथेन देवो याति भुवनानि पश्यन्नः हरि ॐ भूर्भुवः स्वः ॐ नमस्ते रुद्रमन्यव उतो दैकवे नमः बाहुभ्यामुदते नमः जाते रुद्रशिवा धनुरघोरपापकाशिनी तया दत्तं नवासन्तमया गिरिसन्ताभिचाकसीः जामिकोङ्गिरिडान्त विभगस्तवे शिवाङ्गिरिधृताङ्गुरुमायिकोण्डेः मुरुकञ्च शिवेन वजसा त्वा गिरिराज वदामहे जतानः सर्वमि जगदक्ष्मको सुमना अजवचदति वक्ता प्रीतमा देव्यो विगग अह्योश्च सर्वाच भयन्त सर्वाच यातु धान्योदराजिः अशौचिस्ताम्र अरुण उद बृहषमङ्गल जय जय नको रुद्रा अभितो दिक्षुश्रिता रात्रशो वेका गोयेड इमहे अढज वज्रपति नीलग्रीव विलोहिता उदेनङ्गोपा अदृशन्नदृशन्नुदहार्य सदृशो मृडयादिना नमस्तो नीलग्रीवाय षद्राक्षाय मीडुके अतोजे अशेषतवान् अहन्तेभ्यो करन् नमः प्रपूज्य धनवन् त्वमुभयोरात्न्योर्जाम्
जास्तते हस्तैकवः पराता भगवो गपाभिजं धनुः कपर्दिनो विषल्लो बाणवामुद अनेषन्यशयायिकव आपुरुषनिकङ्गतिः जाते तिरमेडुटमस्ते बभूवते धनुः तया समान विश्वतस्त्वमयक्ष्मया परिभुजः परिदे धन्वना हे तिरसमान प्रणक्तो विश्वतः अतो ज इकुतिस्तवारे अटमन्निदेहितम् अवदत्य धनुष्टुभगोणहत्राक्षसदे कुदे निषेड्यठल्यानमुखादिवो नः सुमनाभव नमस्त आयुधाय नाथताय कृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तवदन्वने मानो महन्तमुदमानो अर्वकं मानौक्षन्तमुदमानौक्षितं मानपतिः पितरं मातरं मानः प्रियास्तनवो रुद्ररीरिकः मानस्तोगे तनये मान आयुकिमानो गोकुमानो अटवे कुरीरिकः मानो वीरान् रुद्रभामिनो बधिरविगमन्तः सदमित्वाहवामहे नमो हिरण्यबाहवे सेनानेति साञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सचपेञ्जराय दुःखेमदे पतीनां पतये नमो नमो हरिकेशाय पविदिने पुष्टानां पतये नमो नमः बभृशाय व्याधिनेनानां पतये नमो नमः भवसेते जगतां पतये नमो नमः रुद्राय दत्तायने क्षेत्राणां पतये नमो नमः सूताय हन्तये वनानां पतये नमो नमः रोहिताय शुभतये वृक्षाणां पतये नमो नमः भुवन्तये वाजुष्कृताजोगदीनां पतये नमो नमः मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उचेर्गोखाजाकरनन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते शतवानां पतये नमो नमः क्षमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमो निकङ्गिणे कुकुभाय तेनानां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमो नमो वञ्चते परिपञ्चते स्थायूनां पतये नमो नमो निकङ्गिणे इकुदिमते तस्कराणां पतये नमो नमः इष्करायभ्यो जिज्ञागुंशदभ्यो मुषणदां पतये नमो नमो श्रीमद्भ्यो नक्तञ्जृतभ्यो विकरन्दानां पतये नमो नमः उष्णेक्षिणे गिरिचराय कुलञ्चानां पतये नमो नमः इकुमतभ्यो धनवानि बचवो नमो नमः आतनवानेभ्यः प्रतिददाने बचवो नमो नमः आयुषदभ्यो शतबचवो नमो नमः विश्रदभ्यः विदुपश्चवो नमो नमः शुभदभ्यो जागृतबचवो नमो नमः शयानेभ्ये आसीने बचवो नमो नमः सृष्टेभ्यो धावद बचवो नमो नमः शवाभ्यः नमावति बचवो नमो नमः स्वेभ्यो शोभति बचवो नमो नमः आभ्यादिनेभ्यो विविदन्ति बचवो नमो नमः उग्रव्यात्रिकोत्री बचवो नमो नमो गणेभ्यो गणपति बचवो नमो नमो व्रातेभ्यो व्रातपति बचवो नमो नमः गुरुषेभ्यो कृष्णपति बचवो नमो नमः विरोभेभ्यो विश्वरूपे बचवो नमो नमः सेनाभ्यः सेनानि बचवो नमो नमो रथीभ्यो रथे बचवो नमो नमः क्षत्रिभ्यः ठाङ्ग्रेत्र बचवो नमो नमो माध्भ्यो रभके बचवो नमो नमः नमस्तक्षभ्यो रथकारे बचवो नमो नमः कुलालेभ्यः करमारे बचवो नमो नमो निकादेभ्यः पुञ्जिषे बचवो नमो नमः सुलेभ्यो मृगयो बचवो नमो नमः स्वेभ्यः डोपति बचवो नमो नमः भवाय च रुद्राय च नमः शरवाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधनवरे च नमो गिरिशयाय च शिपिविष्टाय च नमो वेडुटमाय च कुमते च नमो ऋषभाय च वामनाय च नमः प्रियते च प्रकीयते च नमः प्रदाय च सर्पते च नमः अगनाय च प्रथमाय च नमः आढवे चाजिराय च नमः टेकन्याय च शेप्याय च नमः ऊर्म्याय च वशन्याय च नमः नादेयाय च दीप्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमः मध्यम्याय च बकलभ्याय च नमः जगन्याय च पदन्याय च नमः सोऽप्याय च प्रतिसज्जाय च नमः जाम्याय च क्षेम्याय च नमः श्लोकाय च वशन्याय च नमः ऊर्वर्ज्याय च कल्याय च नमः वन्याय च कक्षाय च नमः सर्वाय च प्रतिसर्वाय च नमः आशुकेणाय च सुरताय च नमः सूराय च उपेदिने च नमः बिलमिने च कवचिने च नमः वरमिने च वरूतिने च नमः श्रुताय च श्रुतसेनाय च नमः दुन्दुभ्याय च हरण्याय च नमः
नमः त्रिषण्वे च प्रमथाय च नमः श्रुत्या नमः आशु श्रुत्याय च नमः आशुकेणाय च सुदताय च नमः सूराय च उपेदिने च नमः बिलमिने च कवचिने च नमः बरमिने च बरोदिने च नमः श्रुताय च श्रुतसेनाय च नमः दुन्दुभ्याय च अरण्याय च नमः त्रिषण्वे च प्रमथाय च नमः निकङ्गिणे च कुदिमते च नमः तीक्ष्णे कवे च आयुधिने च नमः स्वायुधाय च सुतधनवने च नमः श्रोत्याय च पथ्याय च नमः काट्याय च नेप्याय च नमः कोल्याय च सृश्याय च नमो नादेयाय च वैषन्त्याय च नमः कोप्याय च वट्याय च नमः वेद्याय च तप्याय च नमः मेघ्नाय च विद्युत्याय च नमः बरख्याय च नमः बाध्याय च रेशम्याय च नमः वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुण्याय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वद्याय च दूरे वद्याय च नमः हन्त्रे च हनीयते च नमः वृक्षेभ्यो हरिकेटेभ्यो नमस्ताराय नमः नम्बवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवधराय च नमः पार्याय च वरजाय च नमः प्रतणाय च तरणाय च नमः तीर्थ्याय च कुल्याय च नमः षडप्याय च फेन्याय च नमः निकत्याय च प्रवज्याय च नमः केकोश्ल्याय च क्षिण्याय च नमः कपर्दिने च पुलस्तये च नमः हिरण्याय च प्रपत्याय च नमः भार्याय च गोष्ठ्याय च नमः स्थलप्याय च गैज्याय च नमो हृदयाय निवेक्याय च नमः काट्याय च गौरिष्ठ्याय च नमः शोषक्याय च हरित्याय च नमः पाकोणप्याय च रजस्याय च नमो लोभ्याय च लोप्याय च नमः ऊर्भ्याय च सूर्भ्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुर्माणाय च विकृतिने च नमः आकिदते च प्रखीदते च नमः ईकुकर्तभ्यो धनुष्कृतवच्छवो नमो नमो वाक्किरिकेभ्यो देवानामो हृदयेभ्यो नमः भिक्षुणवतकेभ्यो नमः भिक्षुणत्केभ्यो नमः आनिरतेभ्य द्रापे अन्तुष्पदे दरिद्रनीललोहित आढाम्रजानां मेघां पशुन्नाम भैरमारोग्यमोचनः किञ्चित् नाम मद इमारुद्राय तवशे कपर्दिने क्षेदूराय प्रपरा महीमतिः जताशमसदधिपदे चतुपदे विश्वं पुष्टङ्ग्रामेण मन्निनातुरम्म जाते रुद्रशिवातनोः शिव विषवाः बेगजे शिवारुतजबेगजे दयानो मृडजीवषे परिणो रुद्रशे दुर्भ्रणक्तु पारित्वेकस्य दुर्मतिर्गायोः अवस्थिरा भगवदगतनुक्वमेटुस्तूकाय तनयाय मृड मेटुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कुरुते पठान् आजरपिनाकं विभद्राकैः विकिरिद्रविलोहित नमस्ते अस्तु भगवः चास्ते शत्रुको हेतयोन्यमश्वन्निवपन्तताः शस्त्राणि शस्त्रशो भावुस्तव एतयः तासामीशानो भगवः पराचीना मुखाकृति असङ्ख्याताशहस्राणि चे रुद्र अधिभूम्यां देकाकूढत्रियोजनेव धनवानि तन्मसि अष्टमेनम्यत्रिणव्यन्तरिक्षे भव अधीतेकाकूढत्रियोजनेव धनवानि तन्मसि नीलग्रीवाः सितकण्ठा दिवगो रुद्रापक्षिताः देकाकूढत्रियोजनेव धनवानि तन्मसि नीलग्रीवाः सितकण्ठाः स्रव अध्यक्षमाचराः देकाकूढत्रियोजनेव धनवानि तन्मसि च वृक्षीकुशर्पिञ्जरा नीलग्रीवा विलोहिताः देकाकूढत्रियोजनेव धनवानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः देकाकूढत्रियोजनेव धनवानि तन्मसि जे पताम्पतिरक्ष एलवृता आर्युदः देकाकूढत्रियोजनेव धनवानि तन्मसि जे तीर्थानि प्रचरन्ति सर्गास्तानि गङ्गिण देकाकूढत्रियोजनेव धनवानि तन्मसि जन्य कुपि विदन्ति पात्रे कुपि पदोज्जनान्ना देकाकूढत्रियोजनेव धनवानि तन्मसि ज एतावान् तस्य भूयागोषश्च दिशो रुद्रावितस्तिरे देकाकूढत्रियोजनेव धनवानि तन्मसि नमस्तु रुद्रेभ्यो ये दिवि एकाम्बर्कमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दश दीचिर्दशोर्ध्वाः तेभ्यो नमोऽस्तु तेनो बन्तु तेनो मृडयन्तु तेयन् निगमाचिश्चन द्वेष्टितमेकाञ्चम्बि दद्मः नमस्तु रुद्रेभ्यो चे अन्तरिक्षे एकाम्बात इकवः तेभ्यो दश प्राचीर्दश दश प्रतीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते बन्तु तेनो मृडयन्तु तेयान् दिगमाचिश्चन द्वेष्टितमेकाञ्चम्बि दद्मः नमस्तु रुद्रेभ्यो चे पृथिव्याम् एकामन्नं तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दश दीचिर्दशोर्ध्वाः तेभ्यो नमः
अस्तु तेन पान्तु तेन मृडयन्तु ते यान्ति कमाचन द्वेष्टि तमे जाम्बे तस्मः हरिः ॐ नमस्ते रुद्रमन्यो उदोदयकवे नमः भावभ्यामुदते नमः जाते रुद्रशिवादनो रघुरा पापकाशिनी दयानन्दनवानन्दमया गिरिनन्दाभिजागटे यामि गोङ्गिरिनन्दते विभगतवे शिवागिरितदाङ्कुरमाय घोषेः पुरुगञ्जगदरिवेन भजदाद्वा गिरिराजा बदामटे जतानः सर्वमि जगदैष्मघोषमनाटद देवोचत दिवगदा प्रथमो देव्यो विगगायो सर्वाजवयन्त सर्वाजयातु धान्यो दराजीः पराशुव अटो यस्ताम्र अरुणदुपब्रमङ्गल जेन को रुद्राभितो दिक्षु श्रुताः दृशो वेगा कुहेड ईमये अटो जो सर्वति नीलग्रीवो विलोहितः उदेनङ्गोपा दृशन्नदृशनुदार्यः सदृढो मृडयादिना नमोतु नीलग्रीवाय द्राक्षाय मीडुके अतो ज्येष्ठिषतवानो अन्देभ्यो करन्नमः प्रभोञ्जितनवनतुमपयोराग्न्योर्जामा जातते तैकवः पराता भगवो पपः विजम्दनुः कमरदिनो विशल्यो बाणवामुत अनेषन्नषज्जायिकवः पुरुषनिकङ्गतिः जातेः तिरमीडुटमते बभूव ते धनुः